चतुर्दशः सर्गः अशोकवनिकान्वेषणम्। मुहूर्तं निवध्यात्वा मनसा चाधिगम्यताम् अवप्लुतो महातेजाः प्राकारं तस्य वेश्मनः। स तु संहृष्ट सर्वाङ्गः प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तातो ददर्श विविधान् शुभान् सालान् शोकान् भव्यांश्च चम्पकांश्च सुपुष्पितान् उद्दालकान्नागवृक्षान् च्यूतान् कपिमुखानपि ताम्रवनसञ्चन्नां रदा शतसमावृतां जामुक्तैव नाराचः पुप्लुवे वृक्षवाटिकां स प्रविश्य विचित्रां तां भगैरभिनादितां राजते काञ्चनैश्चैव पादपैः सर्वतो वृतां विहगैर्मृगसङ्घैश्च विचित्रां चित्रकाननाम् उदितादित्यसङ्काशां ददर्श हनुमान् कपिः वृतां नानाविधैर्वृक्षैः पुष्पोपगफलोपगैः कोकिलैः भृङ्गराजैश्च मत्तैर्नित्यनिषेविताम् प्रहृष्टाम् अनुजे काले मृगपक्षी समाकुले मत्तबर्हिणसङ्घुष्टां नानाद्विजगणायुताम् मार्गमाणोवरारोहां राजपुत्रीमनिन्दिताम् सुखप्रसुप्तान् विहगान् बोधयामास वानरः उत्पदद्भिर्द्विजगणैः पक्षैः सालाः समाहताः अनेकवर्णा विविधा मुमुचुः पुष्पवृष्टयः पुष्पावकीर्णा शुशुभे हनुमान् मारुतात्मजः अशोकवनिका मध्ये यथा पुष्पमयो गिरिः दिशा सर्वा प्रधावन्तम् वृक्षषण्डगतं कपिं दृष्ट्वा सर्वाणि भूतानि वसन्त इति मे निरे वृक्षेभ्यः पतितैः पुष्पैरवकीर्णा पृथग्विधैः रराच वसुधा तत्र प्रमदेव विभूषिता सरसिनाते तरवस्तरसाभि प्रकम्पिताः कुसुमानि विचित्राणि ससृजुः कपिना तदा निर्धूतपत्रशिखराः शीर्णपुष्पफलाद्रुमाः निक्षिप्तवस्त्राभरणा धूर्ता इव पराजिताः विहङ्गसङ्घैर्हीनास्ते स्कन्धमात्राश्रयाद्रुमाः बभूवुरगमाः सर्वे मारुतेनेव निर्धुताः निर्धूतकेशी युवतिर्यथा हृदितवर्णका निष्कीटशुभदन्तोष्णीनकैदन्तैश्च वीक्षता तथा लाङ्गूलहस्तैश्च शरणाभ्यां च मर्दिता बभूवाशोकवनिका प्रभग्नवरपादपा महालतानां धामानि रथमत्तरसा कपिः यथा प्रावृषि विन्ध्यस्य मेघजालानि मारुतः स तत्र मणिभूमिश्च राजतीश्च मनोरमाः तथा काञ्चनभूमिश्च ददर्श वचरन् कपिः वापीश्च विविधाकारा पूर्णा परमवारिणः महार्हैर्मणि सोपानैरुपपन्ना ततस्ततः मुक्ता प्रवालसिकताः स्फाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिश्चित्रैस्तिरजैरुपशोभिताः फुल्लपद्मोत्पलवनाश्चक्रवाकोपकूजिताः नत्यूहरुतसङ्घुष्टां ससारसनादिताः दीर्घाभिर्द्रुमयुक्ताभिः सरेद्भिश्च समन्ततः अमृतोपमतो याभिः शिवाभिरुपसंस्कृताः तथा शतैरवतता सन्तानकुसुमावृताः नानागुल्मावृतवनाः करवीरकृतान्तराः तथाम्बूधरसङ्काशं प्रवृद्धशिखरं गिरिं विचित्रकूटं कूटैश्च सर्वतः परिवारितं शिलागृहैरवततं नानावृक्षैः समावृतं ददर्श हरिषा गुलो रम्यं जगति पर्वतं ददर्श च नगात्मान्नदीं निपतितां कपिः ददर्श च नगात् तस्मान्नदीं निपतितां कपिः अङ्कादिव समुत्पत्य प्रियस्य पतितां प्रियां जले निपतिताग्रैश्च पादपैरुपशोभितां वार्यमाणामिव क्रुद्धां प्रमदां प्रियबन्धुभिः पुनरावृत्ततोयां च ददर्श च महाकपिः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां तस्मात् दूरात्
पद्मिन्यो नानाद्विजगणायुताः ददर्श हरिशार्दूलो हनुमान् मारुतात्मजः कृत्रिमां दीर्घिकां चापि पूर्णां शीतेन वारिणा मणिप्रवर सोपानामुक्ता शिखतशोभितां द्विविधैर्मृगसङ्घैश्च विचित्रां चित्रकाननां प्रासादै सुमहद्भिश्च निर्मितां विश्वकर्मणा कृत्रिमैकाननैश्चापि सर्वतः समलङ्कृताम् ये केचित् पादपा तत्र पुष्पोपगफलोपगाः तच्छत्राः सवितर्दिकाः सर्वे सौवर्णवेदिकाः लतावितानैर्बहुभिः पर्णैश्च बहुभिर्वृताम् काञ्चनीं शपामेकां ददर्श हनुमान् कपिः वृतां हेममयीभिः सुवेदिकाभिः समन्ततः सोपश्यद् भूमिभागांश्च गर्तप्रस्रवणानि च सुवर्णवृक्षानपरान् ददर्श गिरिसन्निभान् तेषां द्रुमाणां प्रभया नेरोरिव महाकपिः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः तां काञ्चनैस्तरुगणैर्मारुतेन च वीजितां किङ्किणीशतनिर्घोषां दृष्ट्वा विस्मयमागमत् स पुष्पिताग्रां रुचिरां तरुणाङ्कुरपल्लवां तामारुह्य महावेगः शिंशपां पर्णसंवृताम् इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इतश्चेतश्च दुःखार्तं सम्पतन्तीं यदृच्छया अशोकवनिका चेयं दृढं रम्या दुरात्मनः चम्पकैश्चन्दनैश्चापि वकुलैश्च विभूषिता इयं च नलिनी रम्या द्विजसङ्घनिषेविता इमां सा राममहिषी ध्रुवमेष्यति जानकी सा रामा राजमहिषी राघवस्य प्रिया सती वनसञ्चारकुशला ध्रुवमेष्यति जानकी अथवा मृगसावाक्षी वनस्यास्य विचक्षणा वनमेष्यति चार्येह रामचिन्तानुकर्षिता रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासे रता नित्यं नेष्यते वनचारिणी वनेचराणां सततं नूनं गृह्यते वरा रामस्य दयिता भार्या जनकस्य सुता सती सन्ध्याकालमनाः श्यामा ध्रुवमेष्यति जानकी नदीं चैमां शिवजलां सन्ध्याते वरवर्णिनी तस्याश्चाप्यनुरूपेयमशोकवनिका शुभा स्नुषायाः पार्थिवेन्द्रस्य पत्न्या रामस्य धीमतः यदि जीवति सा देवी ताराधिपनिबाणना आगमिष्यति सावश्यम् इमां शिवजलां नदीम् एवं च मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् अवेक्षमाणस्य ददर्श सर्वं सुपुष्पिते पत्रगणे निलीनः इति श्रीमद् रामायणे सुन्दरकाण्डे 14 सर्गः।